नाङ्गचरदाभ्यो वेदन्तानां पतये नमः। नम उचिषिणे गिरिचरा पुरुञ्चानां पतये नमो नम इदुमदाभ्यो गन्मा इदवत्सवो नमो नम या तन्मानेभ्यः प्रति ददाने वैशवो नमो नम आयच तदभ्यो यतदवैशवो नमो नमो विसृजदाभ्यो वेदभ्यश्चवो नमो नमः स्वपदभ्यो जाग्रतवैष्णवो नमो नमः चायानेनभ्य आसीनेभ्यश्चवो नमो नमः तिष्ठदाभ्यो दावधवैष्यवो नमो नमः सवाभ्य सभापतिवैष्यवो नमो नमो द्रव्येभ्यो मुङ्कपदवैष्यवो नमो नम आव्यादिनेभ्यो विविद्यान्तवेशवो नमो नम उगणाभ्यस्व गङ्गादेव्यश्चवो नमो नमो गणपतिवैष्यवो।